अथ श्री राधाकृपाकटाक्षस्तोत्रम्। ॐ मुनीन्द्रवृन्दवन्दिते त्रिलोकशोकहारिणि प्रसन्नवक्त्रपङ्कजे निकुञ्जभूविलासिनि ब्रजेन्द्रभानुनन्दिनि ब्रजेन्द्रसूनुसङ्गते कदा करिष्यसिह मां कृपाकटाक्षभाजनं कृपाकटाक्षभाजनम्। अशोकवृक्षवल्लरी पितानमण्डपस्थिते प्रवालजालपल्लव प्रभारुणाङ्घ्रिकोमले वराभयस्फुरत्करे प्रभूतसम्पदालये कदा करिष्यसिह मां कृपाकटाक्षभाजनं कृपाकटाक्षभाजनम्। अनङ्गरङ्गमङ्गलप्रसङ्गभङ्गुरभ्रुवां सुबिभ्रमं ससभ्रमं दृगन्तबाणपातनैः निरन्तरं वशीकृतप्रतीतनन्दनन्दने कदा करिष्यसिह मां कृपाकटाक्षभाजनं कृपाकटाक्षभाजनम्। तडित्सुवर्णचम्पकप्रदीप्तगौरविग्रहे मुखप्रभापरास्तकोटिशारदेन्दुमण्डले विचित्रचित्रसञ्चरच्चकोरसावलोचने कदा करिष्यसिह मां कृपाकटाक्षभाजनं कृपाकटाक्षभाजनम्। मदोन्मदातियौवने प्रमोदमानमण्डिते प्रियानुरागरञ्जिते कलाविलासपण्डिते अनन्यधन्यकुञ्जराजकामकेलिकोविदे कदा करिष्यसिह मां कृपाकटाक्षभाजनं कृपाकटाक्षभाजनम्। अशेषहावभावधीरहीरहारभूषिते प्रभूतसातकुम्भकुम्भकुम्भिकुम्भसुस्तनि प्रशस्तमन्दहास्यचूर्णपूर्णसौख्यसागरे कदा करिष्यसिह मां कृपाकटाक्षभाजनं कृपाकटाक्षभाजनम्। मृणालबालवल्लरी तरङ्गरङ्गदोर्लते लताग्रलास्यलोलनीललोचनावलोकने ललल्लुलन्मिलन्मनोज्ञमुग्धमोहनाश्रये कदा करिष्यसिह मां कृपाकटाक्षभाजनं कृपाकटाक्षभाजनम्। सुवर्णमालिकाञ्चिते त्रिरेखकम्बुकण्ठगे त्रिशूलमङ्गलीगुणैः त्रिरत्नदीप्तिदीधिते सलोलनीलकुन्तलो प्रसूनगुच्छगुम्फिते कदा करिष्यसिह मां कृपाकटाक्षभाजनं कृपाकटाक्षभाजनम्। नितम्बबिम्बलम्बमानपुष्पमेखलागुणे प्रशस्तरत्नकिङ्किणी कलापमध्यमञ्जुले करीन्द्रशुण्डदण्डिका वरोहसौभगोरुके कदा करिष्यसिह मां कृपाकटाक्षभाजनं कृपाकटाक्षभाजनम्। अनेकमन्त्रनादमञ्जुनूपुरारवस्खलत् समाजराजहंसवंशनिक्वणातिगौरवे विलोलहेमवल्लरी विडम्बिचारुचङ्क्रमे कदा करिष्यसिह मां कृपाकटाक्षभाजनं कृपाकटाक्षभाजनम्। अनन्तकोटिविष्णुलोकनम्रपद्मजार्चिते हिमाद्रिजापुलोमजा विरञ्चिजावरप्रदे अपारसिद्धिवृद्धिदिग्धसत्पदाङ्गुलीनखे कदा करिष्यसिह मां कृपाकटाक्षभाजनं कृपाकटाक्षभाजनम्। मखेश्वरी क्रियेश्वरी स्वधेश्वरी सुरेश्वरी त्रिवेदभारतीश्वरी प्रमाणशासनेश्वरी रमेश्वरी क्षमेश्वरी प्रमोदकाननेश्वरी
ब्रजेश्वरि व्रजाधिपे श्रीराधिके नमोऽस्तु ते श्रीराधिके नमोऽस्तु ते इतीदमद्भुतस्तवं निशम्य भानुनन्दिनी करोतु सन्ततं जनं कृपाकटाक्षभाजनं भवेत्तदैव सञ्चितं त्रिरूपकर्मनाशनं लभेत्तदा व्रजेन्द्रसूनुमण्डलप्रवेशनं राकायां च चिताष्टम्यां दशम्यां च विशुद्धया एकादश्यां त्रयोदश्यां यः पठेत् साधकः शुचि यं यं कामयते कामं तं तं प्राप्नोति साधकः राधा कृपाकटाक्षेण भक्तिः स्यात् प्रेमलक्षणा राधा कृपाकटाक्षेण भक्तिः स्यात् प्रेमलक्षणा इति श्रीराधाकृपाकटाक्षसम्पूर्णम्।